అమ్మాయి వాళ్ళ ఆడవిల్ల ఇట్లా అమ్మడిగా మంగడిగా మంగడిగా బొట్టు పెట్టేసి బొట్టు పెట్టి ఓం సర్వమంగళమాంగళ్యే శివే శరణ్యే త్ర్యంబకే దేవి पुत्रवोदरं धान्यवस्त्रशाजवोदं ध्यानां भवजमानः आयुष्मन्दं करोतवः चन्द्राभां लक्ष्मीनारायण आजा सपड़े ओम तदेव बलं तदेव विद्या बलं दैव बलं तदेव కింది గట్టు 10 నిమిషాల దాకా ఓం పుత్రబోధనం ధాన్యశ్రీహాజాబోధం ప్రజానాం నంగరహోదమాన్యత్తా భావలక్ష్మీడానాతోర్యాభాంత్రేవైకుణే చంద్రసూర్యాగ్ని సర్వాభా శ్రీమహాలక్ష్మీవాస్మహే ధనమఘేర్ధనమాఘేర్ధనం దౌర్యవధనం మగభ ధనమిత్రో వనస్పతరమస్తే వైనదీయం దోమం సోమం ధనస్సుదోమణి వక్ష్యం ధాస్తోమణి అగ్రోధోక్షమాశ్చర్యమాధమావధి భవంతకన్యానాం అర్జుడు ओम तदेव लग्नं तदनं तदेव कालः बलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव गौरीबले देहे कर्मस्वरामहे शुभोक्तकाले सूर्यादीनां लवानां ग्रहाणाम् अत्यन्तसानुकूलता फलसिद्धिरस्तु हिरण्यगर्भगर्भस्थं हेमवीडं विवादः अनन्तपुण्यवर्षान्ते प्रयश्चामहे अङ्गुलीकधारमहोर्धश्च
श्रीवेंकटराम प्रपद्ये लक्ष्मीगणेशरामभावमे आदित्यवर्णे प्रदोषादौ वसुवः तस्य बलनमायान्तराय सभाख्या लक्ष्मीः भैरवामदेव सकलेन्द्रन्नारः राधार्भोदाश्वराश्रयपुण्यतीर्थप्रदाने शुक्तिवाधावरान् ज्येष्ठामक्षिन्नाशयाम्यः अभोधरणञ्चिन्तसभारमयगुधा गन्धद्वारान्तराधर्यामतिष्ठाङ्करेणे ईश्वरे गुरुदानम् प्रजापदा वैदमवता श्रीयमासे प्रेमासंधाने आमसंधाने कीर्तनवन्मेते यजरे प्रियं भावेते आन्तामश्री लक्ष्मीगा भगवाने सूर्यामहने लक्ष्मी ध्यानेदं लक्ष्मीमतगामे यस्यां प्रबोधकारो भवन्ते युप्रजानः एवदो भूतालोरामः श्रियपञ्चका श्रीकाञ्जलिः आन्तरतमस्यैवारकीर्ताः तुषेन्द्रेन्द्रेन्द्रियेवा पद्माश्रयवद्भौरोद्भाषे भद्रन्ते ब्रह्माम्बरस्ता पद्माक्षी यदाव्यः अशराय भौराय ददाय महादने धनं मेधा धैर्यन्तर्वगामाधृतये पुत्रपौत्रधन्धान्यमस्मिषाय भवता विजयनान्तमजमादाय सुन्दरवरवा चन्द्राभां लक्ष्मीदानां गौर्याभान्तरेवेन्द्रे चन्द्रसूर्याग्निसर्वाभः देवः लक्ष्मीदास्मे धनमध्यर्धनवायोधं सूर्योधनं बलः धनमिन्द्रोवनस्वनमस्ते वैनदेयं सोमं कृहृदन्तः सोमं नरस्लोनि मत्कृधास्लोनि नक्राधोजमाश्चर्यमनमरे ज्ञानं भक्तानां श्रीतोक्तमधिवेक्ता परजन्मदे देवाभद्रः भ्रवन्तधर्मीयानं प्रपदितरे पद्मप्रिये पद्मने पद्मासे पद्माले पद्मधराय दासे विश्वप्रिये विश्वमनालकुलत्पालः मेषनत्वा यासा पद्मासनस्ता विपुलगणितपद्मत्राय दासे गम्भीरवर्णशुभ्रवस्तोदया लक्ष्मी धिवेन्द्रे वनगरस्ते लक्ष्मी धिवेन्द्रे वनगरस्ते सामहेमुक्तै नित्यं सा पद्मासनस्ता मम प्रदे सर्वमङ्गलयुक्तः लक्ष्मी क्षीरसमुद्रराजः श्रीरङ्गधामेश्वरी दासे गोदुसंस्कृतालोकैकदेवाम्बरा श्रीमन्मन्दकटाक्षलक्ष्मीर्महेन्द्रङ्गादा स्वान्त्रैलोककुटुम्बेश्वरजा वन्दे मुकुन्दप्रिया उत्तरबोधनन्दान्यवस्त्रशाधागोतन्त्रशानामावतिमाता आयुष्मन्द्रहृदमानन्द्राभागश्रीराहगौर्याभान्तरे चन्द्रसूर्याख्यधर्माभान्तरे धनमध्यर्थनं वा यौधनं गौर्याधनं बलः धनमिन्द्रम् అమ్మ తెరపత్రం అందుకోండి తెరపత్రము రాజా సపడే భజన